पुण्य मंगलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणे पुण्यैर्महर्षिः त्रोष्टुयमानोऽप्यगुणो विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। मन्यः वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 15 पाठः गतपाठः प्रवृत्तः। क्षणमेकम्। अस्मिन् पाठे तावत् आदौ घ्रस्संज्ञायां न इति यद्वार्तिकम् आरब्धमासीत् विगतपाठे, तत्र व्याघ्र इति प्रयोगस्य साधनाय वि आ उपसर्गद्वयपूर्वकात् घ्राधातोः शप्रत्ययः न भवति संज्ञायां गम्यमानायां। तत्र तु भिन्नः एव प्रत्ययः भवति, कप्रत्ययः भवति। अतः व्याघ्र इत्येव प्रयोगः भवति, व्याजिघ्रः इति प्रयोगः नैव भवति इति अस्माभिः तत्र सविस्तरं पठितम्। तदनन्तरम् अनुपसर्गाल् लिम्प विन्दधारि पारि वेद्युदेजि चेति साहिभ्यश्च इति सूत्रं पठितुमारब्धम्। अस्य च कानिचन उदाहरणानि दृष्टानि। तत्र उक्तं शः स्यात्, नाम उपसर्गः यदा न भवति एतेभ्यः लिम्प इत्यादिभ्यः धातुभ्यः तदा शप्रत्ययो भवति। लिम्पति इति लिम्पः, विन्दति इति विन्दः, धारयते इति धारयः, पारयः, वेदयः, उदेजय, चेतयः। सातिः एषः सौत्रः धातुः भवति। अस्मात् नाम सौत्रः हेतुमण्यन्तः नाम अणिगन्तः एषः धातुः भवति। अतः सातयः इति रूपं सिद्धं भवति इति तत्र पठितम्। ततः उक्तं वासरूपन्यायेन क्विपि सात् परमात्मा, नाम सात् इत्यपि रूपं भवति। तत्र प्रयोगः अपि दर्शितः, सात्वन्तः भक्ताः, परमात्मावन्तः एते भक्ताः सन्ति इति। ततः एतावान् विषयः अस्माभिः पठितः। एषः अस्माकं क्रमे 15 पाठः प्रवृत्तः आसीत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य 16 पाठः अस्माकं क्रमे आरब्धः भवति मन्ये। तत्र अग्रे पठामः चेत् साति साहि सूत्रे किमासीत्? साहिभ्यश्च साहि इत्येतस्य विषये उच्यते। उदाहरणं साधनीयमस्ति साहयः। तर्हि तदेव उक्तं शः मर्षणे चुरादिः हेतुमण्यन्तो वा
नाम शः धातुः यः मर्षणार्थकः वर्तते, सः चुरादिगणेऽपि पठितः वर्तते। अथवा हेतुमण्यन्तः अपि एषः धातुः गृहीतुं शक्यते। नाम हेतुमति च इत्यनेन शुद्धात् सः धातोः अथवा शः धातोः प्रेरणार्थकं निचं कृत्वा अपि एतद् उदाहरणं वयं साधयितुं शक्नुमः इति भावः। एकक्षणं रेकार्ड् आन् अस्ति। तर्हि अस्तु, चुरादिगणस्य वा णिच् भवतु, हेतुमण् वा भवतु, तत्र उभयथापि रूपसिद्धिस्तु भवति। तर्हि शः धातुं स्वीकुर्मः। शः धातुः हकारान्तः, धात्वादेः शः सः इत्यनेन सूत्रेण धातोः आदौ विद्यमानस्य शकारस्य स्थाने सकारादेशः क्रियते। सः णिच्, णिचः इ अवशिष्यते, चकारस्य इति संज्ञा, णकारस्यापि संज्ञा, अवशिष्टः भवति इकारः। अत उपधायाः इत्यनेन उपधः वृद्धिः अपि भवति। साः इ, साहि इति रूपं सिद्धं भवति। नाम इति सनाद्यन्तधातुः सिद्धः भवति। साहि एतस्य अण्यन्तत्वात्, णिचः च सनादित्वात् सनाद्यन्ताधातवः इत्यनेन धातुः भवति। साहि इत्येतस्मात् ततः अनुपसर्गाल् लिम्पबिन्दुधारिपारिवेदिदेयि चेति साति साहिभ्यश्च इत्यनेन सूत्रेण शप्रत्ययः भवति। साहि श, श एतस्य अकारः अवशिष्टः भवति। ततः धातोः गुणः सार्वधातुकार्धधातुकयोः इत्यनेन तस्य अय इति आदेशः। साहय अ, साहय विभक्तिकार्यं कुर्मश्चेत् साहयः इति रूपं सिद्धं भवति। सहते, यः सः साहयः भवति, अथवा सहनं कारयति यः सः अपि साहयः भवति इति अस्ति तस्य अर्थः मन्ये। ततः अग्रे प्रत्युदाहरणानि कानिचन उच्यमानानि सन्ति, तेषां विषये पश्यामः। मन्ये साहाय्यः एतावत्पर्यन्तः विषयः स्पष्टः स्यात्। अनुपसर्गात् किं प्रलिपः इति कथ्यते। नाम उपसर्गः अपेक्षितः। यत्र तु उपसर्गः विशेषेण पठितः तत्र तु उपसर्गः भविष्यति एव। विशेषण कुत्र पठितः? उदेजि इत्यत्र पठितः अस्ति, तत्र उद् इति उपसर्गः पठितः अस्ति। परन्तु यत्र तु अन्ये ये धातवः सन्ति तेभ्यः यदि उपसर्गः वर्तते तर्हि तु तत्र शप्रत्ययः न भवति। तदेव अनुपसर्गात् किं प्रलिपः, तर्हि प्र उपसर्गपूर्वकात् अत्र लिप् धातुः एव अस्ति। लिप उपदेः यः धातुः अस्माभिः लिम्पः इत्यत्र पठितः। अतः प्रकृते कप्रत्ययः न भवति, क्षन्तव्यः, शप्रत्ययः न भवति। शप्रत्ययः यदि स्यात् तर्हि शेमुचादीनाम् इत्यनेन तत्र नुमागमः अपि स्यात्। लिम्पः इत्यत्र यथा नुमः श्रवणं भवति मकाररूपेण, तद्वत् अत्रापि नुमः श्रवणात् प्रलिम्पः इति अनिष्टं रूपं स्यात्। अतः प्रकृते तत्र शप्रत्ययः न भवति अनुपसर्गादित्युक्तत्वात्। तर्हि कः प्रत्ययः भवेत् इति चेत् कः इत्येव प्रत्ययः भवति। केन सूत्रेण? युगपधज्ञा प्रीतिरः कः, तच्च सूत्रं पूर्वं पठितम् अस्माभिः। लिपधातुः इगुपधः वर्तते, लकारोत्तरवर्ती इकारः अत्र इगुपधः अस्ति। अतः अस्मात् कप्रत्ययः भवति।
क एतस्य ककारस्य इति संज्ञा भवति अ इति अवशिष्यते। प्रलिप अ मेलनेन प्रलिप तत्र विभक्तिकार्ये कृते प्रलिप इति अत्र विशेषः अस्ति। मन्ये एतत् प्रत्युदाहरणमपि स्पष्टं स्यात्। एवं खलु महोदय? आम् आचार्य, आम्। सम्यक्। इदानीम् अत्र अग्रे वार्तिकम् अस्ति। नौ लिम्बेर्वाच्यः इति अस्ति। नाम अनुपसर्गात् इति निषेधः सर्वेषु उपसर्गेषु सत्सु न प्रवर्तते। द्वाविंशत्याम् उपसर्गेषु एकः तादृशः उपसर्गः अस्ति यदि सः उपसर्गः लिपधातोः पूर्वं प्रयुज्यते तदा तु शप्रत्ययः भवत्येव इति भावः इति वार्तिकस्य अर्थः। तर्हि नि उपसर्गपूर्वकात् उदाहरणं प्रदत्तम् अस्ति निलिम्पा इति। निलिम्पाः देवाः, निलिम्पाः देवाः इति। तर्हि तत्र नि उपसर्गपूर्वकात् लिपधातोः सूत्रेण नाम अनुपसर्गा लिम्बबिन्दु धारिपारि वेदिदेयि चेत् साहिभ्यश्चेत्यनेन सूत्रेण शप्रत्ययः न प्राप्यते। यतः अनुपसर्गात् इत्युक्तम् अस्ति, तत्र तु उपसर्गः अस्ति नि इति। अतः एव वार्तिकं वक्तुम् आपतितं। नौ नाम नि इति उपसर्गे लिम्पधातोः शप्रत्ययः वक्तव्यः इति। अतः अत्र नि इति उपसर्गः अस्ति चेदपि लिपधातोः शप्रत्ययः भवति, तस्य अकारः अवशिष्यते। शेमचादिनाम् इत्यनेन नुमः आगमः भवति, अनुस्वारः परसवर्णम् इत्यादिकं कृत्वा निलिम्प इति रूपं भवति। तस्य प्रथमाविभक्तेः बहुवचने जस् प्रत्ययः भवति। निलिम्पा जस् निलिम्पा अस् प्रथमयोः पूर्वसवर्ण इत्यनेन पूर्वसवर्णदीर्घः निलिम्पास् देवाः ससजुषोरुः इत्यनेन रुत्वं निलिम्पारुदेवाः। ततः भोवगोवगोव पूर्वस्य योषि इत्यनेन रुस्थाने यकारः निलिम्पाय देवाः। तदनन्तरं लोपशाकल्यस्य इत्यनेन यकारस्य लोपः निलिम्पा देवाः इति। लोपशाकल्यस्य अश् जपगडदश् आम् इति तस्य लोपः भवति निलिम्पा देवाः इति रूपं सिद्धं भवति। सम्यक् मन्यः? आम् आचार्य, आम्। उत्तमम्। इदानीम् अग्रे पुनः अत्र वार्तिकम् अस्ति। इदानीं विन्द धातुः पठितः खलु सूत्रे। आम्। तस्मात् पूर्वं यदा उपसर्गः भवति तदा तु शप्रत्ययः न भवति इति तु स्पष्टं। परन्तु कानिचन पदानि सन्ति यानि पदानि विन्दधातोः पूर्वम् उपपदरूपेण प्रयुज्यन्ते चेत् तर्हि विदधातोः शप्रत्ययः भवति। धातुः विद् विद् शप्रत्ययः भवति। तर्हि तदर्थम् अनुशासनं क्रियते। वार्तिककारः तत्र एतमपि विषयं पूरयति, कथयति। गवादिषु विन्देः संज्ञायाम् इति। नाम गवादयः केचन शब्दाः वर्तन्ते अथवा कानिचन पदानि सन्ति, तेषु उपपदेषु सत्सु विद् धातोः शप्रत्ययः भवति, परन्तु संज्ञायां गम्यमानायाम् एव। तर्हि पश्यन्तु उदाहरणं गोविन्दः इति। तर्हि गाः विन्दति इति एतादृशः विग्रहः कर्तुं शक्नुमः। तत्र गो शस् विद् इत्यवस्थायां गवादिषु विन्देः संज्ञायाम् इति शप्रत्ययः भवति। सुब्लुक् गोविद् श एतस्य अकारः अवशिष्यते। गोविद् अ
शेमुचादिनाम् इत्यनेन नुम् नुमः आगमः भवति। अतः गो विन्द आ ततः तत्र मेलनेन गोविन्द ततः सुप्रत्ययः सस्य ऋतुविसर्गे सति गोविन्दः इति अत्र रूपसिद्धिः भवति। अत्र पश्यन्तु अस्य निर्वचनम् इतोपि सुन्दरतया करोति व्याख्याता। पश्यन्तु गाः गाः काः उपनिषदः। गोशब्दस्य बहवः अर्थाः भवन्ति मान्ये। गोशब्दस्य इन्द्रियम् इत्यपि अर्थः भवति। अस्माकं शरीरे पञ्च ज्ञानस्य गावः सन्ति, पञ्च कर्मणः गावः सन्ति। नाम पञ्च ज्ञानेन्द्रियाणि सन्ति, पञ्च कर्मेन्द्रियाणि सन्ति। अपि च उपनिषदः कृते अपि गोशब्दस्य प्रयोगः वाङ्मये दृश्यते। अतः पश्यन्तु गाः उपनिषदः न उपनिषदः यः वाक् अस्ति, या वाक् अस्ति, उपनिषद् वाणी, उपनिषद शब्दः यः वर्तते तदेव महान् भेदः नास्ति। गाः अर्थात् उपनिषद् वाचः, उपनिषदः वाचः ये शब्दाः वर्तन्ते प्रमाणतया विन्दति इत्यर्थः। नाम उपनिषदः वाचः प्रमाणरूपेण विन्दति, जानाति। अतः सः तादृशः अत्र नाम यः सः भवति गोविन्दः। अत्र धातुः अदादिगणस्थः एव अस्ति। क्षणमन्तम् यतः तत्र शप्रत्ययः नाम जुहोत्यादिभ्यश्रुः तुदादिगणस्थ सम्यक् तुदादिभ्यश्चः इति अस्ति खलु एकक्षणं विद् अदादि ज्ञानार्थे सम्यक् सम्यक् तर्हि जानाति इति मया सम्यक् एव अर्थः अत्र नाम उपनिषद्वाचः याः वर्तन्ते ताः वाचः प्रमाणतया यः विन्दति अर्थात् जानाति सः गोविन्दः भवति। अथवा गाः आत्मप्रियारूपेण जानाति, अवगच्छति अथवा मन्यते। गाः नाम गावः, लौकिकाः गावः। सः अपि गोविन्दः नाम श्रीकृष्णस्यापि काचित् प्रसिद्धा संज्ञा एषा भवति। अपि च अस्माकं भगवान् श्रीकृष्णः अपि उपनिषदः प्रमाणरूपेण स्वीकरोति। अतः तादृश अर्थे सत्यपि श्रीकृष्णस्य अर्थः अत्र गोविन्दशब्दस्य स्वीकर्तुं शक्यः। अतः एवं रीत्या गोविन्दशब्दस्य सिद्धिः भवति मान्या। एवमेव अन्यत अपि एका संज्ञा अस्ति अरविन्दम् इति। कमलफलार्थे तत्र एषः शब्दः प्रयुज्यते। अन्येपि बहवः अर्थाः अस्य भवितुम् अर्हन्ति। तर्हि अराणि विन्दति इति अरविन्दम्। तत्र अस्मिन् विषये व्याख्याता किमपि कथयति। अरविन्दं चक्रे नाभिनेम्योः अन्तरालप्रोतानि काष्ठानि अराणि। पश्यन्तु अरं किं भवति अथवा अराणि कानि। अरशब्दस्य अर्थः अपि ज्ञातव्यः। अरशब्दस्य अर्थं यदा जानीमः तदा अरविन्दशब्दस्यापि अर्थः सम्यक्तया ज्ञातुं शक्यते। तर्हि चक्रे नाम चक्रं भवति खलु, यथा रथस्य चक्रं भवति अथवा द्विचक्रिकायाः चक्रं भवति, बैक्यानस्य चक्रं, कार्यानस्य चक्रं, रथस्य चक्रं, किमपि चक्रे नाभिनेम्योः अन्तरालप्रोतानि काष्ठानि
इदानीं नेमि शब्दः चक्रस्य नाभि नाम मध्यभागः। नेमि नाम मध्यभागात् ऊर्ध्वं योजितः कश्चन अवान्तरभागविशेषः। एकक्षणं कोशमपि पश्यन् अस्मि। नेमिः नेमिचक्रः जिनविशेषः तिनि तिनिशवृक्षः मधुरः तिनाश दैत्यविशेषः कालनेमि इत्यादि आसीत् परन्तु नेमि एकक्षणम् चक्रपरिधिः यस् यस् मया पूर्वं सम्यगेव उक्तमस्ति वदामि चक्रस्य नाभिभागः नाम मध्यभागः नेमिभागः नाम तस्य मध्यभागात् अपि ऊर्ध्वं कश्चन इतोपि गोलाकारकः भागविशेषः तयोः अन्तरालप्रोतानि नाम तयोः मध्ये भवन्ति यानि काष्ठानि प्रोतानि नाम तत्र स्थितानि काष्ठानि अथवा स्थापितानि काष्ठानि तानि अराणि भवन्ति तानि अराणि तत्सदृशानि दलानि विन्दति इति अरविन्दं नाम तत्सदृशानि दलानि दलानि तस्य भागाः यथा कमले भवन्ति कमलस्य पुष्पं भवति कमलस्य पुष्पे तादृश आकृतिविशेषः भवति यथा कस्यचन चक्रस्य मध्ये नाभिनेम्योः अन्तरालमध्ये काष्ठानाम् आकृतिः भवति तथा अतः कमलस्य एषा प्रसिद्धा संज्ञा भवति अरविन्दम् इति तद् अस्ति खलु प्रायः भागवतश्लोकः अस्ति वा महात्म्यश्लोकः अस्ति करारविन्देन पादारविन्दम् मुखारविन्दे विनिवेशयन्तम् वटस्य पत्रस्य पुटे शयानम् बालं मुकुन्दं मनसा स्मरामि करारविन्देन तर्हि कवयः तत्र बहुविधरीत्या उपमाः कुर्वन्ति नाम श्रीकृष्णः यदा लघुः अस्ति शिशुः अस्ति तदा स करारविन्देन नाम कररूपिणा कमलेन नाम तस्य हस्तः कमलवत् अस्ति तथा सुकोमलः सुन्दरश्च करारविन्देन पदारविन्दं तस्य पादौ अपि अरविन्दभूतौ एव कमलभूतौ कमलसदृशौ सुन्दरौ सुकोमलौ स्तः लघु लघु बालाः भवन्ति खलु स्वकीयं पादं गृहीत्वा मुखे स्थापयन्ति तथा सः श्रीकृष्णः करारविन्देन स्वकीयं पादारविन्दं मुखारविन्दे पश्यन्तु मुखमपि श्रीकृष्णस्य कमलसदृशं सुन्दरं वर्तते अतः करारविन्देन पादारविन्दं गृह्णाति पादारविन्दं गृहीत्वा मुखे च स्थापयन् मुखे विनिवेशयन्तं मुखे स्थापयन्तं बालं मुकुन्दं मनसा स्मरन् अतः कवयः कथं शब्देषु उपमादिभिः अलङ्कारैः उपमादिभिः अलङ्कारैः अलौकिकं सौन्दर्यं पूरयन्ति अपि च नाम एषा भाषा नास्ति परन्तु साक्षात् तत्र सरस्वती रूपेण सुन्दरं शरीरं स्वीकृत्य अस्माकं पुरतः विराजमाना अस्ति तथा अस्मान्यः एतत् प्रसङ्गवशात् किञ्चित् मया श्लोकः स्मृतः भवद्भिः एषः विषयः स्पष्टश्चेत् वयम् अग्रे गच्छामः अन्ते आमाम् एतत् बालमनोरमायाम् अन्ते कर्मण्यन् अपवादः शः इति तद्वत् नाम इदानीम् अराणि विन्दति अराणि इति कर्मपदम् अस्ति एवं गाः वाचः नाम गाः विन्दति अत्रापि गाः इति कर्मपदम् अस्ति प्रथम द्वितीयविभक्तेः बहुवचनम् अस्ति प्रथमानं द्वितीयविभक्तेः बहुवचनम् अस्ति अराणि विन्दति इत्यत्रापि अराणि इति द्वितीयविभक्तेः बहुवचनम् अस्ति अतः कर्मणि उपपदे सति धातोः कर्मण्यण् इत्यनेन अण् भवति यथा कुम्भं करोति इति कुम्भकारः इत्यादौ
तत् यदि अत्र अण् स्यात् तर्हि तु गोविन्दः इति रूपं न स्यात्, अरविन्दः इत्यपि रूपं न स्यात्, अणि परतः लघुपदगुणः स्यात्, गोवेदः इति रूपं स्यात्, अरवेदम् इति रूपं स्यात्, अपेक्षितं तु अरविन्दं, नाम नुम् आगमः न स्यात्, अपि च अनिष्टः लघुपदगुणः अपि स्यात्। तत् न भवेत् इत्येतदर्थं तस्य एषः अपवादः, नाम कर्मण्यण् इति सूत्रस्य एषः वार्तिकेन उक्तः शप्रत्ययः अपवादः भवति। नाम कर्मण्यणं प्रबाध्य एषः शप्रत्ययः गोविन्दः अरविन्दम् इत्यादिषु प्रयोगेषु प्रवर्तते इति भावः। स्पष्टा पंक्तिः महोदय? आम् आचार्य। तर्हि अग्रे गच्छामः। समीचीनम्। अग्रे सूत्रमस्ति ददाति दधात्योर्विभाषा इति। तत्र ददाति दधात्योः एतत् षष्ठी विभक्तेः द्विवचनम् अस्ति नान्यत्। ददातिश्च दधातिश्च, ददाति दधाति तयोः, ददाति दधात्योः एव विभाषा इति प्रथमान्त। ददाति ददात्योः इति षष्ठी या श्रूयते सा षष्ठी न तु स्थानषष्ठी अस्ति न च सम्बन्धषष्ठी अस्ति। एषा षष्ठी तु पञ्चम्यर्थषष्ठी अस्ति, नाम पञ्चम्यर्थे एषा षष्ठी प्रयुक्ता अस्ति। तथापि भवति यथा वेदे विभक्तिः काचित् श्रूयते परन्तु तस्याः विभक्तेः अर्थः अन्यः एव भवति। एवमेव छन्दोवत् सूत्राणि भवन्ति इति न्याये सूत्राणि अपि वेदवत् एव भवन्ति इति कृत्वा अत्रापि तादृशी व्यवस्था अवलोक्य। अतः ददाति दधात्योः इत्यत्र या षष्ठी विभक्ति अस्ति सा षष्ठी विभक्तिः पञ्चम्यर्थे अस्ति। अतः तस्मादित्युत्तरस्य इति तत्र विषयः उपस्थितः भवति। अनुपसर्गाल्लिम्पबिन्दुधारिपारिवेदिदेति चेति साधिसाहेभ्यश्च इति सूत्रात् अनुपसर्गात् इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। तत्र शः स्यात् इति लाघवेन सूत्रार्थः उक्तः। अस्माभिः सम्यक्तया पूर्णतया च सूत्रार्थः ज्ञातव्यः। यत् ददाति अर्थात् दुदाय धारण पोषणयोः इति भवति धातुः। दधाति क्षन्तव्यं, ददाति इत्यत्र दुदाय दाने इति भवति धातुः इत्यत्र। दधाति इत्यत्र तु दुधाय धारणपोषणयोः इति भवति धातुः। तर्हि एभ्यः विभाषा अर्थात् विकल्पेन शप्रत्ययः भवति इति अस्ति सूत्रस्य अर्थः। उदाहरणं पश्यामः। उदाहरणमस्ति ददः इति। तत्र दा धातु दुदाय इति भवति, तस्य दा इति अवशिष्यते, ञकारस्य डु इत्येतस्य च इतसंज्ञा भवति। दा धातोः ददाति दधात्योर्विभाषा इत्यनेन सूत्रेण तत्र विकल्पेन शप्रत्ययः भवति। दा श एतस्य अवशिष्यते अ ततः प्रकृते आम् एकक्षणं सा शः पूर्वं किमपि अन्यत् स्मरन् अस्मि। विन्द अस्तु गोविन्द गोविन्द अरविन्द
अस्तु, सम्यक् अस्ति, किमपि नास्ति, अन्यथा किमपि स्मृतवान्, अग्रे गच्छ। हा, ददाति, हा, दा धातोः शप् प्रत्ययः कृतः, तस्य अ अवशिष्यते। कर्तृर्थ सार्वधातुकः एषः शप् प्रत्ययः अस्ति इति कारणात् कर्तरि शप् इत्यनेन शप् प्रत्ययः अपि भवति। नैव, शप् तु न भवति खलु, यतोहि एषः, हा भवति भवति भवति, परन्तु तस्य श्लुः भवति, केन? जुहोत्यादिभ्यः श्लुः इत्यनेन, नाम न तिष्ठति सः। एषा प्रक्रिया अपेक्षिता अस्ति। पश्यन्तु, शृण्वन्तु। दा श, श केन कृतः? दुदादिधातुर्विभाषा इत्यनेन कृतः। श एतस्य किम् अवशिष्यते? अ। दा अ, ततः शप् इत्यस्य हा, यः शप् विकरण प्रत्ययः भवति कर्तृशप् इत्यनेन, तस्य जुहोत्यादि श्लुः इत्यनेन श्लुः भवति। श्लुः यदा जायते तदा श्लौ इत्यनेन सूत्रेण धातुः द्वित्वं भवति। दा दा अ, अ नाम शप् प्रत्ययस्य अवशिष्टः अस्ति एषः अ। शपः तु श्लुः जातः, श्लुः नाम अदर्शनमेव, परन्तु तादृश श्लौ परतः, नाम तादृश श्लुनाम्ना व्यवह्रियमाणे अदर्शने परतः धातोः द्वित्वं भवति। तत्र दादा अ, पुनः अभ्यासकार्यं भवति, ह्रस्वः इत्यनेन अभ्यासस्य ह्रस्वः भवति। ददा अ, ततः प्रकृते सार्वधातुकमपि इत्यनेन ङिद्वद्भावः अस्ति एव श प्रत्ययस्य, अतः श्नाभ्यस्तयोरातः इत्यनेन सूत्रेण दा इत्यत्र विद्यमानस्य आकारस्य लोपः भवति। द द अ मेलनेन ददा विभक्तिकार्यं कृत्वा ददः इति रूपं साधय। ददः ददौ ददाः एवं रीत्या रूपाणि भवन्ति मान्यः। अग्रे किं कथयति पश्यामः। दधः इत्यपि रूपम् अस्ति। तर्हि यः ददाति सः ददः भवति, यः दधाति नाम धारणं पोषणं वा करोति सः दधः भवति। समाना एव रूपसिद्धिः अस्ति, किञ्चित् अभ्यासकार्यं भिन्नम् अस्ति। धा धातोः शप् प्रत्ययः तस्य केन सूत्रेण ददातिर्विभाषा इत्यनेन तस्य अ अवशिष्यते। दा अ कर्तरि शप् इत्यनेन शप् भवति, परन्तु जुहोत्यादिगणस्थः एषः धातुः इति कारणात् जुहोत्यादिभ्यः श्लुः इत्यनेन तस्य शप् प्रत्ययस्य श्लुः भवति, अतः श्लौ इत्यनेन धातोः द्वित्वं भवति। धा धा अ इति भवति। ततः आम्, अभ्यासः ह्रस्वः भवति। ध धा अ, ततः अभ्यासे चर्च इत्यनेन अभ्यासस्य जष्टुं भवति। धकारस्य स्थाने दकारः आगच्छति। द दा अ, ततः तदेव श्नाभ्यस्तयोरातः, तदेव सार्वधातुकमपि इत्यनेन शप्रत्ययः ङिद्वत् अस्ति एव, तादृशः ङित् परतः अपेक्षितः भवति श्नाभ्यस्तयोरातः इत्यस्मै सूत्राय। अतः श्नाभ्यस्तयोरातः इत्यनेन सूत्रेण तत्र आकारस्य लोपः भवति। दध् अ मेलनेन दधः, ततः विभक्तिकार्यं कृत्वा दधः इति रूपं सिद्धं भवति। तर्हि यः धारणं करोति अथवा यः पोषणं करोति सः दधः भवति। रामशब्दवत् एव रूपाणि अत्रापि ज्ञातव्यानि। दधः दधौ दधाः इत्येव। इति तु शप्रत्ययपक्षे एषः प्रयोगः अथवा एतत् प्रयोगद्वयम् अस्माभिः साधितं। कथयति पक्षे वक्ष्यमाणो णः, नाम पक्षे णप्रत्ययः अग्रे वक्ष्यते। केन? अत्र पश्यन्तु, एतत् सूत्रं यदा पठिष्यति स्याद्यधासृसंसर्गतीण वसावहृदिः श्लिषश्वसश्च, एतेन तत्र णप्रत्ययः वक्ष्यते, तदा दायः धायः तत्र दत्तं स्यात् वा पश्यामः। पृथग्ग्रहणाज्ञापक
पृथग्ग्रहणम् अवश्यप्रत्यक्षायः अत्र पश्यन्तु दायः धाय एतत् प्रयोगद्वयम् अग्रे आगमिष्यति। तर्हि यस्मिन् पक्षे ददाति धात्योर्विभाषा इत्यनेन शप् प्रत्ययः न भवति तस्मिन् पक्षे धायः इति रूपं धायः इति च रूपं भवति। तत्र किमपि नास्ति। दा धातोः णप्रत्ययः भविष्यति शार्दधासुर इत्यादि सूत्रद्वारा तस्य अवशिष्यते। आतो युक् चण् कृतोः इत्यनेन युगागमः भवति। दाय दाय विभक्तिकार्यं कृत्वा दायः धाय धाय विभक्तिकार्यं कृत्वा धाय। अर्थः सः एव यः अर्थः ददः एतस्य वर्तते। नाम यः ददाति सः ददः अथवा दायः, यः दधाति सः दधः अथवा धायः इत्येवं तत्र अर्थविवरणम् अत्र भवति। समीचीनं। तर्हि एषः एकः विषयः अस्ति। नाम पक्षे कः प्रत्ययः भवति इत्यपि अस्माकं कृते सूचितम्। एकः विषयः इतोपि अत्र मुख्यः अस्ति। तत्र कथयति अनुपसर्गादित्येव, अर्थात् अनुपसर्गात् लिम्पबिन्दुधारिपारिवेद्यदेचि चेति साति साहिभ्यश्च अस्मात् सूत्रात् अनुपसर्गात् इत्यस्य पदस्य अनुवर्तनं भवत्येव इति अर्थः। अतः अनुपसर्गात् एतस्य अनुवृत्तौ तर्हि कः अर्थः लब्धः भवति? अर्थात् दा धातोः धा धातोः च शप् प्रत्ययः तदा एव भविष्यति यदि कोऽपि उपसर्गः प्रयुज्यमानः नास्ति। यदि तु उपसर्गः प्रयुज्यमानः भविष्यति तदा तु शप् प्रत्ययात् भिन्नः एव प्रत्ययः भविष्यति। तर्हि सः कः? सः अस्ति क प्रत्ययः। सः केन भवति? आतश्चोपसर्गे इत्यनेन भवति। तर्हि प्रददाति इति प्रदः, प्रदधाति इति प्रधः। तर्हि प्रदा आतश्चोपसर्गे इत्यनेन क प्रत्ययः, प्रदा क एतस्य अवशिष्यते प्रदा ततः आतो लोप इति च इत्यनेन आकारस्य लोपः भवति। प्रद प्रद विभक्तिकार्ये कृते प्रदः इति रूपं सिद्धं भवति। ततः प्रधः इति भवति। प्रधा क एतस्य अवशिष्यते। प्रधा ततः आ इत्येतस्य विभक्तिकार्ये कृते क्षन्तव्य आ एतस्य आतो लोप इति च इत्यनेन आकारस्य लोपः भवति। प्रध प्रध ततः विभक्ति कुर्मः चेत् प्रधः इति रूपं सिद्धं भवति। समीचीनं, स्पष्टमस्ति महोदय? आम् आम् आचार्य। उत्तमं। तर्हि वयम् अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रमस्ति ज्वलिति कसन्तेभ्यो णः। सम्यक्। अत्र सूत्रस्य पदच्छेदः द्रष्टव्यः वर्तते। पदच्छेदः अत्र अस्ति विशेषः। ज्वल इति येषां ते ज्वलतयः ज्वलितयः। पश्यन्तु अत्र पश्यन्तु व्याख्यातारं पश्यन्तु। ज्वल इति नाम आदिः येषां ते ज्वलितयः। सूत्रे इति शब्दः अत्र पश्य। इति शब्दः आरम्भवाचकः अस्ति मन्ये। इति अस्ति विशेषः। इति एतस्य शब्दस्य अन्ये अर्थाः अपि भवन्ति। सामान्यतया वाक्येषु अस्माभिः अव्ययत्वेन प्रयुज्यते। अत्र अपि अव्ययत्वेन एव इति शब्दः अस्ति, परन्तु प्रकृते इति शब्दः आदिवाचकः अस्ति, आद्यर्थे प्रयुक्तः वर्तते। अतएव मूले किमुक्तम्? इति शब्दः आद्यर्थः। नाम इति यः शब्दः वर्तते सः आदिः नाम आरम्भार्थकः। ज्वलादि इति वक्तुं शक्यते खलु? अत्र ज्वलति इति शक्यते। ज्वलादिकसन्तेभ्यः णः इति वक्तुं शक्यते।
किन्तु तत्र सूत्रकारस्य इच्छा, सः स्वतन्त्रः कदाचित् इति आम् शब्दः आरम्भवाचकः अपि भवति, आदिपर्यायः अपि भवति इति अस्मादृशानां कृते बोधनाय इति शब्दः अत्र तेन ज्ञात्वापि प्रयुक्तः स्यात्। एवं सूत्ररचनायां सूत्रकारः स्वतन्त्रः इत्येव अस्माभिः तत्र अवधार्य अग्रे आम् गन्तव्यम्। आम् सम्यक्। तर्हि पश्यन्तु। आ, आ, तर्हि कथं विग्रहः कर्तव्यः इति चेत् ज्वलतयश्च ते, अत्र पश्य, ज्वलतयश्च ते कसन्ताश्च, ज्वलिति कसन्ताः, तेभ्यः ज्वलिति कसन्तेभ्यः। बहुव्रीहि गर्भ इतरेतरयोगद्वन्द्व समासः अस्मिन् पदे अस्ति। पंचमी विभक्तेः बहुवचनं भवति। णः णः इति तु प्रथमाविभक्तेः एकवचनान्तं पदं भवति। समीचीनम्। अग्रे कथयति, तज्जातम् इति शब्दः आद्यर्थः अस्ति। उत्तमम्। अग्रे तु प्रकृते तदेव ददा ददः ददाति धातुर्विभाषा इत्यतः विभाषा इति अनुवर्तते। किञ्च अनुपसर्गाल्लिम्बुबिन्दधारिवारिवेदिवेदि चेति साधिताभ्यश्च इत्यनेन अनुपसर्गादित्यपि अनुवर्तते। तच्च वयं दलकृत्ये तस्य प्रयोजनम् इतोपि स्पष्टतया ज्ञास्यामः। अस्तु। तत्र सूत्रार्थं पश्यन्तु। ज्वलादिभ्यः कसन्तेभ्यः वा णः स्यात् इति। नाम ज्वलादिगणे केचन धातवः पठिताः वर्तन्ते, तेभ्यः अपि च तादृशाः धातवः येषाम् अन्ते अ, कस् इति स्यात्। न न हा। ज्वलादयः धातवः ज्वल इत्यतः आरभ्य कस् धातुं यावत्, एते ज्वलादयः कसन्ताः धातवः चेत् तेभ्यः विकल्पेन णप्रत्ययः भवति। इदानीम् अहमत्र एतद् वदामि, तदेव पश्यन्तु। व्याख्याता स्पष्टतया कथयन्नस्ति। ज्वलदीप्तौ इत्यारभ्य कसगतौ इत्येवम् अन्तेभ्यः, नाम धातुपाठे यत्र ज्वल धातुः पठितः ततः कस् कस् नाम ज्वल धातोः आरभ्य कस् पर्यन्तं ये सन्ति धातवः, तावत् पर्यन्तं ये धातवः सन्ति तेभ्यः णप्रत्ययः कर्तृत्वविकल्पेन भवति इति भावः। तर्हि धातुपाठे ज्वलादयः कसन्ताः धातवः कुत्र सन्ति इति जिज्ञासायां तत्र धातुपाठस्य अहं दर्शनं कारयामि। पश्यतु। ज्वल ज्वल दीप्तौ, सम्यक्। आम्, एतत् भ्वादिगणे अस्ति। ज्वल चल एतन् एकः अपरः अपि अस्ति। एक ज्वल ज्वल एतन् स्वीकुरु। हा, अत्र पश्य। ज्वल दीप्तौ, चल कंपने, जलघातने, टल वैक्लव्ये, ट्वल् इत्यपि अस्ति। वैकल्ये, एतद् वैकल्ये अस्ति ट्वल्। स्थल स्थाने, तस्य स्थल इति अवशिष्यते। हल विलेखने, णल बन्धने, गन्धे बन्धने च तस्य नल् इति अवशिष्यते। पालगतौ, बलप्राणने, धान्यावयवरोधने च, कुल महत्त्वे, कुल संज्ञाने, बन्धुषु च, शलगतौ, हुल गतौ हिंसायां संवरणे च,
पत्लु गतौ पतति पततः पतन्ति इति भवति। क्षल सञ्चालने, क्वथ निष्पाके, पथ गतौ, मध्ये मध्ये एक ए ए ए एका एदित् भवति एषः धातुः, परन्तु तत्र अनुबन्धलोपं कृत्वा लिखितः सत्यते। मध्ये विलोडने, टुवं भवति एषः धातुः, टुवम् उद्गीरणे, भ्रमु चलने, क्षरसञ्चलने, दृ स्थगने, क्षः मर्षणे, रमु क्रीडायाम्, एषः शद्ल इति भवति, अनुबन्धलोपादिकं कृत्वा धात्वादेशः सः इति कृत्वा सद् अवशिष्य। शद्ल विशरणगत्यवसादने, शद्ल शातने, एषापि मूलतः शद्ल इति भवति। कृश आह्वाने रोदने च, कुच सम्पर्चन कौटिल्य प्रतिष्ठम्भ विलेखनेषु, बुध अवगमने, रुह बीजजन्मनि, कसगतौ, एते कसन्ताः सन्ति। भ्वादिगणे एव एते सर्वेपि अन्तर्भवन्ति। तर्हि सूत्रं वदति ज्वल इति धातुतः आरभ्य कसन्ताः ये सन्ति धातवः तेभ्यः वा विकल्पेन णप्रत्ययः भवति कर्तृर्थे। तर्हि यस्मिन् पक्षे णप्रत्ययः न भवति तस्मिन् पक्षे अच् प्रत्ययः भवति इत्यपि कथयति। अच् प्रत्ययः अस्माभिः पूर्वं नन्दिग्रहिपचादिभ्यो ल्योनिन्यचः इत्यनेन सूत्रेण पठितः एव अस्ति। सम्यक्, अतः रूपाणि साधयामः। ज्वालः ज्वलः इति। अच् भवति इत्युक्ते एतद् अवान्तरगणं गणं वा? ज्वलति ज्वलादि। हाँ, भवादिगणे विद्यमानः अवान्तरगणः ज्वला ज्वलधातुतः आरभ्य कस धातुं धातुपर्यन्तः अच्छा। अवान्तरगणः अस्ति। स्पष्टं खलु महोदय? आम् आम् आचार्य। तर्हि पश्यन्तु, पक्षे अच् ज्वालः ज्वलः। तर्हि ज्वल धातोः ज्वल इति दीप्त्यर्थकः यः धातुः तस्मात् णप्रत्ययः भवति। ज्वल ण एतस्य अ अवशिष्य ज्वल अ णित् अस्ति, अतः अत उपधायाः इत्यनेन उपधावृत्तिः भवति। ज्वाल ज्वाला, ज्वलिति इति ज्वालः नाम प्रदीप्तं भवति अतः ज्वलनं भवति यस्य सः ज्वालः। ज्वलनम् एव ज्वालः, प्रदीप्तिः ज्वालः इति। अग्निशिखा भवति खलु, सा ज्वाला अथवा ज्वलः, स्त्रीलिङ्गे अपि एषः शब्दः भवति। यस्मिन् पक्षे तु णप्रत्ययः भवति तस्मिन् पक्षे नन्दिग्रहिपचादिभ्यः न्यूनिन्यच, नाम पचादिगणे अस्य धातोः अन्तर्भावः मन्यते। पचादिगणे अन्तर्भावात् अत्र पक्षे अच् प्रत्ययः अपि भवति, अतः तस्य अ अवशिष्यते। अच् प्रत्यये तु निमित्तानि न सन्ति, अतः उपधावृद्धिरपि न भवति। अतः ज्वल अज्वल विभक्तिकार्यं यदा कुर्मः तदा ज्वलः इति रूपं सिद्धं भवति। तर्हि ज्वलति इति ज्वालः, चलति इति चालः। अस्मिन् अर्थे चल् धातुः, चलकम्पन् इति धातुः अस्ति। णप्रत्ययपक्षे उपधावृद्धिं कृत्वा चालः इति रूपं। यस्मिन् पक्षे णप्रत्ययः न भवति तस्मिन् पक्षे तदेव अच् प्रत्ययः एव भवति, केन नन्दिग्रहिपचादिभ्यः ण्यच, अतः चलः। अतः यः चलति नाम कम्पते, चलकम्पने इति अस्ति खलु, अतः सामान्यतया चलनं करोति यः सः चालः अथवा चलः इति रूपद्वयं भवति।
इदानीम् अग्रे अत्र विशेषः विचार्यते। नाम प्रकृते अणप्रत्ययस्य नाम क्षम्यताम् अनुपसर्गात् इत्यस्य पदस्य अनुवर्तनं भवत्येव इत्युक्तं खलु। अतः तदेव उच्यमानमस्ति अत्र अनुपसर्गादित्येव। नाम प्रकृते अनुपसर्गात् इति अनुवर्तते एव। सम्यक्। अतः रूपं साध्यते उज्ज्वलः इति। तर्हि तत्र उद् उपसर्गात् ज्वल धातुः भवति। तस्मात् यदि अनुपसर्गात् इत्यस्य अत्र अनुवृत्तिः न स्यात् तर्हि गणप्रत्ययः अपि स्यात्। सः तु धातुः। उपसर्गः कः आचार्य? उद् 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 ओ उद्। ठीक। उद् इति दकारान्त। उद् ज्वल इति धातोः अत्र अच् प्रत्ययः एव भवति। नाम अनुपसर्गात् इति अनुवृत्तिः आयाति इति कृत्वा उपसर्गः यदा भवति ज्वरादिभ्यः धातुभ्यः पूर्वं यदा उपसर्गः भवति तदा एतेभ्यः धातुभ्यः शप् प्रत्ययः णप्रत्ययः न भवति, अपि तु तद् नन्दिग्रहिपचादिभ्यः ल्युणिन्यचः इत्येवम् अच् एव भवति। उद् ज्वल अ। ततः स्तोश्चुनाश्चुः इत्यनेन सूत्रेण दकारस्य जकारादेशः उज् ज्वल अ मेलनेन उज्ज्वल ततः विभक्तिकार्यं कृत्वा उज्ज्वलः उज्ज्वलति इति उज्ज्वलः इति रूपं सिद्धं भवति। स्पष्टम्? आचार्य अत्र आम्। शप् प्रत्ययः भवितुम् अर्हति खलु? केन? अनुपसर्गात् इति तत्र अनुवृत्तिः आयाति। आ, शप् प्रत्ययः अपि अत्र कर्तुं शक्यते खलु? केन सूत्रेण महोदय? पूर्वं पठितं खलु अनुपसर्गात् लिम्ब विन्द्। तत्र ज्वल धातुः अस्ति वा? तत्र ज्वलजातु नास्ति। नास्ति इति कारणात् शप् प्रत्ययः भवितुं न। अस्तु अतः अस्तु। अन्ततः पचादिगणं प्रति एव गन्तव्यं भवति। अतः नन्दिग्रहितचादिभ्यः लुणिन्यचेन अच् प्रत्यये सति उज्ज्वलः इति प्रयोगः सिद्धः। सम्यक् मान्यः? आम् आम् आचार्य। ततः अग्रे वार्तिकम् एकं तत्र अस्ति। तनोते रूपसङ्ख्या इत्यस्ति। नाम तन् इति धातुः अस्ति तनुविस्तारे स्वादिगणस्थः। तस्मात् धातोः अपि णप्रत्ययः वक्तव्यः। प्रत्ययः कथनीयः। एषः ज्वलादिकसन्धेषु नान्तर्भवति कारणात् अस्य वार्तिकस्य अपेक्षा जाता। अपि च उच्यते इह अनुपसर्गात् इति विभाषा इति च न सम्बध्यते। तनोतेरुपसंख्यानमिति वार्तिके अनुपसर्गात् लिम्बविन्ददः हरिवारिविद्युदेजेरि इति सूत्रात् अनुपसर्गात् इत्यस्य या अनुवृत्तिः आयाति तस्याः अनुवृत्तेः सम्बन्धः अत्र नास्ति। अतः सोपसर्गात् तन् धातोः अपि णप्रत्ययः भवितुमर्हति। किञ्च ददाति दधात्योर्विभाषा इत्यतः विभाषा इत्यस्यापि अत्र सम्बन्धः नास्ति। कथमिदम् उच्यते इति चेत् व्याख्यानं कथं क्रियते? लक्ष्यं पुरस्कृत्य लक्ष्यानुरोधेन एव तत्र व्याख्यानं क्रियते इति भावः। तर्हि प्रकृते उदाहरणं पश्य। अवतनोति इति अवताणः इति प्रयोगः अस्ति। तत्र अव उपसर्गपूर्वकात् तन धातोः यः प्रत्ययः क्रियते
सः भवति णप्रत्ययः प्रकृतवार्तिकेन क्रियते। अवतानः एतस्य अर्थाः कोशेषु दृश्यन्ते। सन्ताने अधोमुखे लताप्रदाने च। लताशतरवततामवतानशतैस्तथा इति रामायणस्य कश्चन प्रयोगः अपि दृश्यते कल्पद्रुमे। व्याख्यातविशेषेण एतस्य अर्थं कथयति वा? उपसङ्ख्यानं न सम्बध्यते। अवदान इत्येव भाष्ये उदाहरणादि अस्तु, अर्थविषये चर्चां न करोति, परन्तु तदेव सन्तानस्य कृते अपि उच्यते। अधोमुखे अधोमुखम् अस्ति यत्किमपि वस्तु तदपि अवतानम् इति वदामः। अपि च लताप्रताने च, लतायाः प्रतानं नाम अधः प्रति गमनं, तादृशमपि अवतानशब्देन व्यवहर्यते। अस्तु, तर्हि पूर्वकात् तन् इति धातोः प्रकृते अणप्रत्ययः एतेन वार्तिकेन विद्यते। अतः तत्र अव तन् अ अत उपधायाः इत्यनेन उपधाः वृद्धिः भवति। अवतान अवतान इति रूपं सिद्धम्। अवतान इति स्पष्टं मन्ये? लक्ष्मणन् जी स्पष्टम्? आम् आम् आचार्य। समीचीनं महोदय। तर्हि अद्यतनपाठः एतावदेव भवतु। अग्रिमसूत्रे केचन विचाराः सन्ति इतोपि स्याद्युदाहसुरसंसर्वतीनवसावश्लिश्वसश्च अपि च। अत्र उत्तरोत्तरं सन्ति केचन विशिष्टाः व्यावहारिकाः प्रयोगाः। एतद् वयम् अग्रिमपाठे पठामः। अद्यतनपाठम् अत्रैव उपसंहरामः। अस्तु महोदय, आम् आम् आचार्य, मण्डलं सम्यक्। कुर्मः। ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि त्रयम्। श्रौत्रार्हन्ति जने पुण्यैर्महर्षिभिरहरदिवम् तोष्टुयमानोऽप्यमनो विभुर्विदयते तराम्। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणस्यास्य एषः षोडशः पाठः अस्माकं क्रमे सम्पन्नतामगात्। अग्रिमे पाठे अग्रिमं स्याद्वेदहासृ इत्यादि सूत्रं स्वीकृत्य वयं पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्तु महोदय, धन्यवादः। शुभदिनम्।